श्री भवान्यष्टकम् न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न भ्रातिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानि भवाधावपारे महादुःखभीरु प्रपात प्रकामी प्रलोभी प्रमत्तः कुसंसारपास प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि दानं न चाध्यानयोगं न जानामि तन्त्रं न चास्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर्गतिस्त्वं गतिस्त्वं त्वमेका भवानि कुकर्मी कुसङ्गी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि इति श्रीमदादिशङ्कराचार्यविरचितं भवान्यष्टकं सम्पूर्णं श्रीभवान्यष्टकं न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भ्रात्यो न भर्ता
न जाया न विद्या न भ्रातिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानी भवाधावपारे महादुःखभीरु प्रपात प्रकामी प्रलोभी प्रमत्तः कुसंसार पास प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि दानं न चाध्यानयोगं न जानामि तन्त्रं न चास्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर् गतिस्त्वं गतिस्त्वं त्वमेका भवानि कुकर्मी कुसंगी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुद्रष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि इति श्रीमदादिशङ्कराचार्य विरचितं भवान्यष्टकं सम्पूर्णं श्रीभवान्यष्टकं न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भ्रत्यो न भर्ता न जाया न विद्या न भ्रातिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानि भवाधावपारे
महादोखभीरु प्रपात प्रकामी प्रलोभी प्रमत्तः कुसंसार पास प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि दानं न चाध्यानयोगं न जानामि तन्त्रं न चास्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर् गतिस्त्वं गतिस्त्वं त्वमेका भवानि कुकर्मी कुसंगी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुद्रष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि इति श्रीमदादिशङ्कराचार्य विरचितं भवान्यष्टकं सम्पूर्णं श्रीभवान्यष्टकं न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भ्रत्यो न भर्ता न जाया न विद्या न भ्रातिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानि भवाधावपारे महादोखभीरु प्रपात प्रकामी प्रलोभी प्रमत्तः कुसंसार पास प्रबद्धः सदाहं
gati sangati stuntvameka bhavani na janami danam na cha dhyana yogam na janami tantram na cha stotra mantram na janami pujam na cha nyasa yogam gati stam gati stam tvameka bhavani na janami punyam na janami tirtham na janami muktim layam va kadachit na janami bhaktim vratam vapi matar gati stvam tvameka bhavani kukarmi kusangi kubuddhi kudasah kulacharhinah kadacharlinah kudrashtihi kuvakya prabandhah sadaham gati sangati tvameka bhavani prajesam ramesam mahesam suresam dinesam nisitheswaram va kadachit na janami chanyat sadaham saranye gatisto tvameka bhavani vivade visade pramade pravase jale chanale parvate satrumadhe aranye saranye sada mam prapahi gati stam gati stam tvameka bhavani anatho daridro jararogayukto mahachidadinah sada jadyavaktrah vipatau pravishtah pranashtah sadaham gati stam tvameka bhavani iti srimadadi sankaracharya virachitam bhavanyashtakam sampurnam Sri Bhavanyashtakam na tato na mata na bandhur na data na putro na putri na vratyo na varta na jaya na vidya na vratir mamaiva gati stam gati stam tvameka bhavani bhavadhavapare mahadukhbhiru prapat prakami pralobhi pramatah kusansar pas prabadha sadaham gati sangati stun tvameka bhavani na janami danam na cha dhyana yogam
na janami tantram na cha stotra mantram na janami pujam na cha nyasa yogam gati stam gati stam tvameka bhavani na janami punyam na janami tirtham na janami muktim layam va kadachit na janami bhaktim vratam vapi matar gati stvam gati stvam tvameka bhavani kukarmi kusangi kubuddhi kudasaha kulacharhinaha kadacharlinaha kudrashtihi kuvakya prabandha sadaham gati stvam gati stvam tvameka bhavani prajesam ramesam mahesam suresam dinesam nisitheswaram va kadachit na janami chanyat sadaho saranye gatisto gatisto tvameka bhavani vivade visade pramade pravase jale chanale parvate satru madhye aranye saranye sada mam prapahi gati stvam gati stvam tvameka bhavani anatho daridro jararogayukto mahachidadinah sada jadyavaktraha vipatau pravishtah pranashtah sadaham gatistvam gatistvam tvameka bhavani iti Srimadadi Sankaracharya virachitam bhavanyashtakam sampurnam Sri bhavanyashtakam natato namata nabandhur nadata naputro naputri navratyo navarta na jaya na vidya na bratirma maiva gati stum tvameka bhavani bhavadhava pare maha dukh bhiru prapata prakami pralobhi pramataha kusansar pas prabadha sadaham gati svam gati svam tvameka bhavani na janami danam na cha dhyana yogam na janami tantram na cha stotra mantram na janami pujam na cha nyasa yogam
गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर् गतिस्त्वं गतिस्त्वं त्वमेका भवानि कुकर्मी कुसंगी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुद्रष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि इति श्रीमदादिशङ्कराचार्य विरचितं भवान्यष्टकं सम्पूर्णं श्रीभवान्यष्टकं न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भ्रत्यो न भर्ता न जाया न विद्या न भ्रातिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानि भवाधावपारे महादुःखभीरु प्रपात प्रकामी प्रलोभी प्रमत्तः कुसंसारपाश प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि दानं न चाध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानि न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं
लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर गतिस्त्वं त्वमेका भवानि कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः कुद्रष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं त्वमेका भवानि प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानि अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतिस्त्वं त्वमेका भवानि इति श्रीमदादिशङ्कराचार्य विरचितं भवान्यष्टकं सम्पूर्णम्।